वाजिनीवति दीनावित्रियवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत ऋषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषु शिवतमा शिवं बभूव ते धनुः शिवा शरव्याजातवतया नो रुद्रमृडया याते रुद्रशिवा तनुरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीनी यामि शृङ्गिरिशन्तहस्ते बिभर्ष्यस्तले शिवाङ्गिरित्रतां कुरु माहि पुंसी पुरुषैं जगत् शिवेन वचसा त्वा गिरिशाच्चा वदामसि यथा नः सर्वमिज्जगद यक्ष्मगुं सुमना असत् अद्य वोचदति वक्ता प्रथमो दैव्यो भिषक् अहीकश्च सर्वाञ्जम्भयन् सर्वा आशयातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुः श्रिता सहस्रशो वै शागुम्भेण ईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनन् गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि स दृष्टो मृणयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडृषे पतो ये अस्य सत्त्वानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्नियोज्याम् याश्च ते हस्त इषवः पराता भगवो वप अवतत्यधनुस्त्वगुं सहस्राक्षशतेषु ते निशीर्य शल्यानां मुखा शिवो नः सुमना भव विजन् धनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्वायुधाया नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथोय विशुधिस्तवारे अस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृषेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिषीमते पतीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हे ै जगतां पतये नमो नमो रुद्रायातताविने क्षेत्राणां पतये नमो नमः सूताया हन्त्याय वनानां पतये नमो नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवसृताय औषधीनां पतये नमो नमः उच्चैर्घोषाया क्रन्दयते पत्नीनां पतये नमो नमः कृष्णगीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनः आव्याधिनीनां
पतये नमो नमः ककुभाय निषङ्गिने सेनाना पतये नमो नमो निषङ्गिन शिशुधिमधे तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिवागुंसद्भ्यो उष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्चलद्भ्यः प्रकृन्दानां पतये नमो नमः उष्णीषिणे गिरिचराय गुरुञ्चानां पतये नमो नमः शिशुमद्भ्यो धन्वाविभ्यश्च भो नमो नमः आतन्वानेभ्यः प्रतिदानेभ्यश्च भो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च भो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च भो नमो नमः आसीनेभ्यश्च यानेभ्यश्च भो नमो नमः स्वपद्भ्यो चाग्रद्भ्यश्च भो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च भो नमो नमः सभाभ्य सभापतिभ्यश्च भो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च भो नमः नमः आव्याजिनीभ्यो विविद्यन्तेभ्यश्च भो नमो नमः उगणाभ्यस्तृगुंहतीभ्यश्च भो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च भो नमो नमो रतिभ्यो रतेभ्यश्च भो नमो नमो रतेभ्यो रथपतिभ्यश्च भो नमो नमः सेनाभ्यः सेनानिभ्यश्च भो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च भो नमो नमस्तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्माणे भ्यश्च भो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च भो नमो नमः इषुकृभ्यो धन्वकृभ्यश्च भो नमो नमो मृगयुभ्यश्वनिभ्यश्च भो नमो नमः श्वभ्यश्वपतिभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो मीरुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्ध्वये च नमो अग्रियाय च प्रथमाय च नमः आशवे चाधिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावभिन्दते च नमो वर्णिने च वरुतिने च नमो भिल्लिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने चेषु धिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीत्याय च नमः सूत्याय च सरस्याय च नमो नाद्याय च
वैषन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युद्याय च नमः ईन्द्रियाय च तप्याय च नमो वाक्याय च येष्मियाय च नमो वास्तव्याय च वासुपाय च ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमः साम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्ते च हनीयसे च नमो वृक्षेभ्यो हरिवेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च पूर्व्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः शक्त्याय च पेण्याय च नमः सिकत्याय च प्रभाख्याय च नमः हिरण्याय चक्रपत्याय च नमः किगुंशिराय चक्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयय्याय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णषद्याय च नमो पगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वक्रिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्भकेभ्यो नमः आमीभकेभ्यः द्रापे अन्धसरस्वते दरिद्रनीललोहिता एषां पुरुषाणाम् एषां पशूनां मादे मारोमो एषां किञ्चनामत् या ते रुद्रशिवा तनु शिवा विश्वाहवेशजे शिवा रुद्रस्य भेषजीतया नो मृगजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयवीराय प्रपरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृति क्षयवीराय नमसा विधेमते यच्छैञ्चयोश्च मनुराय जे पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकं मान उक्षन्तमुदमानं उक्षितम् मानोवतीः पितरं मोद मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतन ये मान आयुष्मानो गोष्मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदेर्हविष्मन्तो नमसा विधेमते आराते गोघ्न उदपूरुषग्ने क्षयद्वीराय सुन्नमस्येते अस्तु रक्षा च नो अदि च देव गृह्यता च न शर्म यच्च द्विवर्हा स्तुहि श्रुतं गर्तसधं युवानं मृगन्न भीममुपहद्मुग्रम् मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणत्व परित्वेषस्य दुर्मतिरघायोः अवस्थिरामकवध्यश्च विश्वमीर्वस्तोकाय तनयाय मृडया मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्विताय कृत्रिं वसान आचर पिनाकं बिभ्रदागरि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निव पन्तुताः
सहस्राणि सहस्रता बाहुस्तव हेतयः तासामीशानो भगवः पराशीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूयाम् तेषाम् सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाशितिकण्डा शर्वा अधः क्षमाचराः नीलग्रीवाशितिकण्ठादिव गुं रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकासः कपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पतां पथि रक्षय ऐलवृतायव्युधः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः यत्येतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिव्येषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राचेर्दश दक्षिणादश प्रतीचेर्दशोदीचेर्दशोर्वास्तेभ्यो नमस्ते नो मृणयन्तु ते यद्विष्णो यश्च नो वेष्टितं वोजम्भे ददामि त्र्यम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वाभुवनाविवेश तस्मै रुद्राय नमो अस्तु ये ते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तरः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमुष्णु हि यस्विषु सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेसौ मनसाय रुद्रन्नमोभिर्देवमसुरन्धुवस्य अयं मे हस्तो भगवानयं मे भगवत्तरः अयं मे विश्वदे एष चोऽयं शिवाभिमर्शनः ॐ शांति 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 ही ओम अग्ना विष्णु सजोष सेमा वर्धन्तु मांगिरह द्युम्नैर्वाजे भिरागतं वाचश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे नीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तैश्च आधीतैश्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रैश्च मे दक्षश्च मे बलैश्च ओजश्च मे सहश्च आयुश्च मे जराश्च आत्मा च मे धनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थानि च मे पुरुषि च मे शरीराणि च मे ज्येष्ठं च आधिपत्यं च मे मनुश्च मे भामश्च मे वश्च मे वश्च मे देवा च मे महिमा च मे महिमा च मे प्रतिमा च मे वश्मा च मे प्राभूया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्रिश्च मे क्रीडा च मे मोदश्च मे
पञ्चमे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुभतं च मरुद्धं च मरुद्धिश्च मे कृतं च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे शञ्चमे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे फलश्च मे द्रविणं च मे यन्ता च मे भर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संवृच्च मे ज्ञात्रं च मे सोऽष्ट मे रसोऽष्ट मे श्रियं च जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुखं च मे शयनं च मे सुषा च मे सुदिनं च मे ऊच्च मे सुकृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे सपीतिश्च मे ऋषिश्च मे वृष्टिश्च मे जैत्रं च औद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे च मे शुच्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्राश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गमश्च मेणवश्च मे श्यामाकाश्च मे निवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सितताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे प्रकुश्च मे श्यामं च मे लोहं च मे ग्लिश्च आपश्च मे वीरुधश्च औषधयश्च मे कृष्णपक्षं च मे वृष्टपक्षं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ता वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मेमश्च मतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे उषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्रीणौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्योश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अनुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे दिपतिश्च म उपागुंशुश्च मे दर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्त्री च म आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे त्रिग्राह्य ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुधीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे
इदमश्च मे बर्हिश्च मे वेदिश्च मे धिष्णीयाश्च मे श्रुतश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च उपरवाश्च मे ऋषभणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतवृच्च आधवनीयश्च आमीढ्रञ्च मे हविधानञ्च मे गृहाश्च मे सदश्च मे पुरोराशाश्च मे पचताश्च मे वृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरी अङ्गुलयोदिशश्च मे यज्ञेन कल्पं तामृच्च मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च म ऋतुश्च मे व्रतं च मे होरात्रयो दृष्ट्या बृहत्रतन्तरे च मे यज्ञेन कल्पेता गर्भाश्च मे वत्साश्च मे त्र्यपिश्च मे त्र्यपी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्व्यौही च मे पष्टवाच्च मे पष्टौही च म उक्षा च मे वशा च म वृषभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् ध्यानो यज्ञेन कल्पताय चक्षुर्यज्ञेन कल्पताम् श्रोत्रयज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताय यज्ञो यज्ञेन कल्पताम् एकाश्च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे षोडश मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षत्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाचश्च प्रसवश्चापि चश्च क्रतुश्च सुवश्च मूर्धाश्च व्यश्रियश्चान्त्यायनश्चान्त्यश्च भुवनश्च शान्ति शान्ति शान्तिः ॐ यदक्षरपरभृष्टं मात्राहीनं तु यद् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्वसाईश्वर अपराधसहस्राणि क्रियन्ते हर्षं मया दासोऽयमिति मां मत्वा क्षमस्वसाईश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर हरिः ॐ तत्सत् श्रीसाईश्वरार्पणमस्तु स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीमहिषा गोब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः।
गणेश रक्षमा जय गणेश पाहिमा श्री गणेश रक्षमा जय गणेश जय गणेश जय गणेश रक्षमा जय गणेश जय गणेश जय गणेश रक्षमा जय गणेश पाहिमा श्री गणेश रक्षमा लंबोदर गौरी सुत जय गणेश पाहिमा लंबोदर गौरी सुत जय गणेश पाहिमा मंगलकर संकट हर जय गणेश रक्षमा मंगलकर संकट हर जय गणेश रक्षमा जय गणेश जय गणेश जय गणेश रक्षमा जय गणेश जय गणेश जय गणेश रक्षमा जय गणेश पाहिमा श्री गणेश रक्षमा जय गणेश जय गणेश जय गणेश रक्षमा लंबोदर गौरी सुत जय गणेश पाहिमा मंगलकर संकट हर जय गणेश रक्षमा जय गणेश जय गणेश जय गणेश रक्षमा जय गणेश जय गणेश जय गणेश रक्षमा जय गणेश पाहिमा श्री गणेश रक्षमा प्यार कितना सारी दुनिया जानते
Sai Rama. Hai Ram Ram Ram
श्यामा गीत सुधा मधुरम
మధురం మధురం ఆనందం శిరిడి బాబా గీత సుధా Thank you.
दर्शन देख देख जीवा गुरु का दर्शन देख देख जीवा गुरु के चरण तोये पीवा असतो मा सद्गमय तमसो मा ज्योति
ज्योतिर्गमय मृत्योर्मा अमृतम् गमय शांति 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 ही मोस्ट ऑर्डिनरी पीपल लाइक मी डोंट फील स्वामी'स प्रेजेंस व्हाइल वी स्ट्रगल इन आवर लाइफ हाउ कैन वी फील दैट ही इज विथ अस हाउ कैन वी नो दैट ही इज विथ मी आई हैव ऑलरेडी टोल्ड यू दैट आई हैव फेस्ड इनफ नंबर ऑफ चैलेंजेस at various degrees. These are the moments we think the Swami is not with us. I think there was one story one day Swami told, I think it has come as a poem also. In my life, I always see two, in the sands of time, two footprints. And whenever there is some troubled moments, I see only one footprint, Swami. Why are you not with me? And Swami says, yes, that one footprint is mine and I am carrying you during your toughest times. Yes, as I have already shared with you, because of our own karma, we are undergoing some challenges, but it is reduced to such a great extent because of Swami's grace. We are able to face the pain and overcome the challenge and then carry on with the life with His grace. Definitely, we need to realize without the grace of God, we would have just evaporated long time back. This is my humble opinion and learning from life. Dr. Reddy, would you like to add anything? Yeah, this also is very important point. Everything is practice. There's Abhyas Yoga. Practice the presence of God. God is with us. We should have complete conviction about what Swami says. What Swami says, there is only one God. He is omnipresent. That means He is here sitting with us. He is there in Jaffna. He is there in Colombo. He is in Buenos Aires. He is in St. Petersburg. He is there in Germany and everywhere. So we should have the conviction that He is with us. He said repeatedly, inside us, above us, below us, behind us, around us. So we should practice that presence. It's just a question of practice. I would advise you, there's a beautiful book called Practicing the Presence of God by Brother Lawrence. He's a Carmelite monk and he's a cook in the monastery there. And he writes beautifully to his fellow monks. He was a cook. He says he was busy cooking and serving the brother monks, and there is in the clutter and noise of their demands, he says, I was as much in communion with God and the clutter and noise of the kitchen and serving the people as much as I was bending and worshiping at the altar of the Lord. So, because it's constantly in the presence. So, once we know that everything we do, then He's with us. That is why it's very beautiful Shivamanas Stotram. Says Atma Tvam Girijamati. This means I won't say all in Sanskrit. He says, Lord, when I am walking, any place we walk, that is pradakshina for you. Lord, when I am talking, that is all praising your hymn for you. Swami, when I am eating, that is naivedyam I am offering for you. When I am taking a shower, that is doing abhishekam for you. So I am sleeping, that is also is a samadhi sthiti, nidra samadhi sthiti. So yadyat karma karoti tatta takilam shambhota varadram. Everything I do, that means eating, sleeping, drinking, walking, talking, everything is His worship. Then you feel His constant presence. That is the practice of the presence. So when you think like that, when I'm taking shower, but you think, hey, I'm doing abhishekam for Lord Shiva. When I'm walking, instead of thinking just walking, oh, I'm going around the temple of the whole universe is the temple of God. So when you have that spiritualized, that the whole thing is, everything is there, you change the attitude. Spirituality is nothing but changing the attitude. Same thing we will do, but with a different attitude. If
filled with the divinity and love. That is very important. That's how we practice. Please go ahead. Brother, if you, with your permission, I will add shortly a small incident in the life. I think most of you know that I got heart attack. Incidentally, it was September 28th. And morning 6 o'clock, I get an attack. It is doctors, they know how it will be a pain. I'll go to the main topic of how Swami is with us. I informed my wife, there is an acute pain. We are in the first floor within in our own house. We came down. I was able to walk. This is supposed to be the golden hour. So during the golden hour, Swami was with us. I walked all the way upstairs to ground floor, then to the main gate, then into the car. My wife drove the car like an ambulance in the morning. Within 5 minutes, we were there in Prashant Hospital, 6:10. And to our surprise, there was one wheelchair in the car parking area. I just get onto the wheelchair, Lakshmi pushes that. Then we go to the place where, what is that called? The patients, outside patient, OP. Yeah, OP area. To our surprise, there is Dr. Karthikeyan, cardiologist, his team members, all are ready waiting because 1 hour before there was another heart attack patient. He has come, but it was only a mild attack and he is refusing to go for a stent. He says he was adamant he will go only for a bypass surgery. But they have made all the operation theater ready. They have called the doctor. Everybody is ready. And ready-made, I came as a patient, ready. So I missed the point. I gave the mic to Arvind. I heard a voice. Hello, Krishnamurti, you missed your heart attack. How in the time? Okay, okay, sorry. I picked up the mic again. Then heart attack treatment was done. 4 years over. I am with you all. Jai Sai Ram. Om Jai Jagadish Hare, Swami Sakhi Sai Hare, Bhakta Jana Samrakshaka, Bhakta Jana Samrakshaka, Kalki Maheshwara, Om Jai Jagadish Hare, Shashi Vandana Shri Kaya Sarva Praya Pate, Swami Sarva Praya Pate, Ashita Kalpana Deeta, Ashita Kalpana Deeta, Aka Kaya, Om Jai Jagadisha Hare. Mata Pita Guru Nai Namu Nai Antai Nide, Swami Nai Antai Nide, Nada Brahma Jagannatha, Nada Brahma Jagannatha, Nade Kashi.
विद्महे सत्यदेवाय धीमहि तन्नः सर्वप्रचोदयात्। ॐ साईश्वराय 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 विद्महे सत्यदेवाय धीमहि
तन्नः सर्वप्रचोदयात्।